यं यं वापि स्मरन् भावं त्यजत्यन्ते कलेवरं तं तमेवैति कौन्तेय सदा तद्भावभावितः। ಹೇ ಕೌಂತೆಯ, ಅಂತ್ಯಕಾಲದಲ್ಲಿ ಶರೀರವನ್ನು ಬಿಡುವಾಗ ಯಾವ ವಸ್ತುವನ್ನು ಕುರಿತು ಚಿಂತಿಸುತ್ತಾನೋ ಆ ಚಿಂತನಾ ಬಲದಿಂದ ಅದೇ ಗತಿಯನ್ನು ಪಡೆಯುತ್ತಾನೆ. ಓ ಸನ್ ಆಫ್ ಕುಂತಿ, ವಿತ್ ವಾಟ್ ಎವರ್ ಭಾವ, ಸ್ಟೇಟ್ ಆಫ್ ಮೈಂಡ್ a person drops his body, that very state he attains, being ever absorbed in the contemplation of that. यं यं वापि स्मरन् भावं, यं यं वापि स्मरन् भावं, यं यं वापि स्मरन् भावं त्यजत्यन्ते कलेवरं, त्यजत्यन्ते कलेवरं, त्यजत्यन्ते कलेवरं। यं यं वापि स्मरन् भावं त्यजत्यन्ते कलेवरं, यं यं वापि स्मरन् भावं त्यजत्यन्ते कलेवरं, यं यं वापि स्मरन् भावं त्यजत्यन्ते कलेवरं तं तमेवैति कौन्तेय, तं तमेवैति कौन्तेय, तं तमेवैति कौन्तेय सदा सद्भावभावितः, सदा तद्भावभावितः, सदा तद्भावभावितः। तं तमेवैति कौन्तेय सदा तद्भावभावितः, तं तमेवैति कौन्तेय सदा तद्भावभावितः, तं तमेवैति कौन्तेय सदा तद्भावभावितः। यं यं वापि स्मरन् भावं त्यजत्यन्ते कलेवरं तं तमेवैति कौन्तेय सदा तद्भावभावितः। यं यं वापि स्मरन् भावं त्यजत्यन्ते कलेवरं तं तमेवैति कौन्तेय सदा तद्भावभावितः। यं यं वापि स्मरन् भावं त्यजत्यन्ते कलेवरं तं तमेवैति कौन्तेय सदा तद्भावभावितः। ನಮಸ್ಕಾರ, ಧನ್ಯವಾದ, ಶುಭವಾಗಲಿ.